क्षमाप्रार्थना। अपराधसहस्राणि क्रियन्ते अर्निशं मया, दासोऽयमपि मां मत्वा क्षमस्व परमेश्वरि। अपराधभवं चैव तनयस्य पदे पदे, कोपरसः ते लोके केवलं मातरं विना। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत्, तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते। अपराधसहस्राणि क्रियन्ते अर्निशं मया, दासोऽयमपि मां मत्वा क्षमस्व परमेश्वरि। अपराधभवं चैव तनयस्य पदे पदे, कोपरसः ते लोके केवलं मातरं विना। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत्, तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते। क्षमाप्रार्थना। अपराधसहस्राणि क्रियन्ते अर्निशं मया, दासोऽयमपि मां मत्वा क्षमस्व परमेश्वरि। अपराधभवं चैव तनयस्य पदे पदे, कोपरसः ते लोके केवलं मातरं विना। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत्, तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते, नारायणि नमोऽस्तु ते।